ॐ नमः शिवाय। त्रिदलं त्रिगुणाकारं त्रिनेत्रं त्रयायुधं त्रिजन्म पाप संहारं एकविल्वं शिवार्पणम् त्रिशाखैर्बिल्वपत्रैश्च यक्षिद्रः कोमलै शुभे शिवपूजां करिष्यामि एकबिल्वं शिवार्पणम् अखण्डबिल्वपत्रेण पूजिते नन्दिकेश्वरे शुद्ध्यन्ति सर्वपापेभ्यो एकबिल्वं शिवार्पणम् शालिग्रामशिलामेकां विप्राणां जातुमर्पयेत् सोमयज्ञे महापुण्यम् एकबिल्वं शिवार्पणम् दन्तिकोटिसहस्राणि वाजपेयशतानि च कोटिकन्यामहादानम् एकबिल्वं शिवार्पणम् लक्षम्याः स्तनत उत्पन्नम् महादेवस्य च प्रियम् बिल्ववृक्षम् प्रयच्छामि एकबिल्वं शिवार्पणम् दर्शनम् बिल्ववृक्षस्य स्पर्शनम् पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणम् मूलतो ब्रह्मरूपाय मध्यतो विष्णुरूपिणे अग्रतः शिवरूपाय एकबिल्वं शिवार्पणम् बिल्वाष्टकमिदं पुण्यम् यः पठेत् शिवसन्निधौ सर्वपापविनिर्मुक्तः शिवलोकमवाप्नुयात् इति बिल्वाष्टकं सम्पूर्णम् ॐ नमः शिवाय।